श्रीगरुडदण्डकः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। नमः पन्नगनद्धाय वैकुण्ठवशवर्तिने श्रुतिसिन्धुसुधोत्पाद मन्दराय गरुत्मते। नमः पन्नगनद्धाय वैकुण्ठवशवर्तिने श्रुतिसिन्धुसुधोत्पाद मन्दराय गरुत्मते। गरुडमखिलवेदनीडाधिरूढं विशत्पीडनोत्कण्ठिताकुण्ठवैकुण्ठपीठीकृतस्कन्धमीडे स्वनीडागतिप्रीतरुद्रासुकीर्तिस्थनाभोगगाढोपगूढस्फुरत्कण्टकव्रातवेधव्यथा वेपमान द्विजिह्वाधिपाकल्पविश्वार्यमाणस्फटावाटिका रत्नरोचिश्छटा राजिनीराजितं कान्तिकल्लोलिनीराजितम्। जय गरुडसुपर्णदर्वीकराहारदेवाधिपाहारहारिन्दिवौकस्पतिक्षिप्तदम्भोळिदाराकिणाकल्प कल्पान्तवातूलकल्पोदयानल्पवीरायितोद्यच्चमत्कार दैत्यारि जैत्रध्वजारोह निर्धारितोत्कर्ष सङ्कर्षणात्मन् गरुत्मन्मरुत्पञ्चकाधीश सत्यादिमूर्ते न कश्चित् समस्ते नमस्ते पुनस्ते नमः। नाम इदमजहत्सपर्याय पर्याय निर्यात पक्षानिलास्फालनोद्वेलपाथोदिवीची च पेटाहतागाध पाताळभाङ्कार संक्रुद्ध नागेन्द्र पीडा सृणीभावभास्वन्नकश्रेण ये चण्डतुण्डाय नृत्यद्भुजङ्गभ्रुवे वज्रणेदंष्ट्रया तुभ्यमध्यात्मविद्या विधेया विधेया भवद्दास्यमापादयेथा दयेताश्च मे। मनुरनुगत पक्षिवक्त्रस्फुरत्तारकस्तावकश्चित्रभानुप्रिया शेखरस्त्रायतां नस्त्रिवर्गापवर्गप्रसूतिः परव्योमधामन्वलद्वेषु दर्पज्वलद्वाल्यखिल्य प्रतिज्ञावतीर्णस्थिरां तत्त्वबुद्धिं परां भक्तिधेनुम् जगन्मूलकन्दे मुकुन्दे महानन्ददोग्ध्रीं दधिता मुदाकामहीनाम् अहीनाम् अहीनान्तक। षट्त्रिंशद्गणचरणो नरपरिपाटी नवीनगुम्भगणः विष्णुरथ दण्डकोऽयं विघटयतु विपक्षवाहिनी व्यूहम्। षट्त्रिंशद्गणचरणो नरपरिपाटी नवीनगुम्भगणः विष्णुरथ दण्डकोऽयं विघटयतु विपक्षवाहिनी व्यूहम्। विचित्रसिद्धिदस्सोऽयं वेङ्कटेश विपश्चिता गरुडध्वजतोषाय गीतो गरुडदण्डकः। विचित्रसिद्धिदस्सोऽयं वेङ्कटेश विपश्चिता गरुडध्वजतोषाय गीतो गरुडदण्डकः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीगरुडदण्डकः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। नमः पन्नगनद्धाय वैकुण्ठवशवर्तिने श्रुतिसिन्धुसुधोत्पाद मन्दराय गरुत्मते। नमः पन्नगनद्धाय वैकुण्ठवशवर्तिने श्रुतिसिन्धुसुधोत्पाद मन्दराय गरुत्मते। गरुडमखिलवेदनीडाधिरूढं विशत्पीडनोत्कण्ठिताकुण्ठवैकुण्ठपीठीकृतस्कन्धमीडे। स्वनीडागतिप्रीतरुद्रासुकीर्तिस्थना भोगगाढोपगूढस्फुरत्कण्टकव्रातवेधव्यथा वेपमान। द्विजिह्वाधिपाकल्पविस्फार्यमाणस्फटावाटिका रत्नरोचिश्छटा राजिनीराजितं कान्तिकल्लोलिनीराजितम्। जय गरुड सुपर्णदर्वीकराहार देवाधिपाहारहारिन्दिवौकस्पतिक्षिप्तदम्भोळिदाराकिणा कल्प कल्पान्तवातूलकल्पोदयानल्पवीरायितोद्यच्चमत्कार दैत्यारि जैत्रध्वजारोह निर्धारितोत्कर्ष सङ्कर्षणात्मन् गरुत्मन्मरुत्पञ्चकाधीश सत्यादिमूर्ते न कश्चित् समस्ते नमस्ते पुनस्ते नमः। नाम इदमजहत्सपर्याय पर्याय निर्यात पक्षानिलास्फालनोद्वेलपाथोदिवीची च पेटाहतागाध पाताळभाङ्कार संक्रुद्ध नागेन्द्र पीडा सृणी भाव भास्वन्नकश्रेण ये चण्डतुण्डाय नृत्यद्भुजङ्गभ्रुवे। वज्रणेदंष्ट्रया तुभ्यमध्यात्मविद्या विधेया विधेया भवद्दास्यमापादयेथा दयेताश्च मे। मनुरनुगत पक्षिवक्त्रस्फुरत्तारकस्तावकश्चित्रभानुप्रिया शेखरस्त्रायतां नस्त्रिवर्गापवर्गप्रसूतिः परव्योमधामन्वलद्वेषु दर्पज्वलद्वाल्यखिल्य प्रतिज्ञावतीर्णस्थिरां तत्त्वबुद्धिं परां भक्तिधेनुम्। जगन्मूलकन्दे मुकुन्दे महानन्ददोग्ध्रीं दधिता मुदाका महीनाम् अहीनाम् अहीनान्तक। षट्त्रिंशद्गणचरणो नरपरिपाटी नवीनगुम्भगणः विष्णुरथ दण्डकोऽयं विघटयतु विपक्षवाहिनी व्यूहम्। षट्त्रिंशद्गणचरणो नरपरिपाटी नवीनगुम्भगणः विष्णुरथ दण्डकोऽयं विघटयतु विपक्षवाहिनी व्यूहम्। विचित्रसिद्धिदस्सोऽयं वेङ्कटेश विपश्चिता गरुडध्वजतोषाय गीतो गरुडदण्डकः। विचित्रसिद्धिदस्सोऽयं वेङ्कटेश विपश्चिता गरुडध्वजतोषाय गीतो गरुडदण्डकः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीगरुडदण्डकः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। नमः पन्नगनद्धाय वैकुण्ठवशवर्तिने श्रुतिसिन्धुसुधोत्पाद मन्दराय गरुत्मते। नमः पन्नगनद्धाय वैकुण्ठवशवर्तिने श्रुतिसिन्धुसुधोत्पाद मन्दराय गरुत्मते। गरुडमखिलवेदनीडाधिरूढं विशत्पीडनोत्कण्ठिताकुण्ठवैकुण्ठपीठीकृतस्कन्धमीडे। स्वनीडागतिप्रीतरुद्रासुकीर्तिस्थना भोगगाढोपगूढस्फुरत्कण्टकव्रातवेधव्यथा वेपमान। द्विजिह्वाधिपाकल्पविस्फार्यमाणस्फटावाटिका रत्नरोचिश्छटा राजिनीराजितं कान्तिकल्लोलिनीराजितम्। जय गरुड सुपर्णदर्वीकराहार देवाधिपाहारहारिन्दिवौकस्पतिक्षिप्तदम्भोळिदाराकिणा कल्प। कल्पान्तवातूलकल्पोदयानल्पवीरायितोद्यच्चमत्कार दैत्यारि जैत्रध्वजारोह निर्धारितोत्कर्ष सङ्कर्षणात्मन् गरुत्मन्मरुत्पञ्चकाधीश सत्यादिमूर्ते न कश्चित् समस्ते नमस्ते पुनस्ते नमः। नाम इदमजहत्सपर्याय पर्याय निर्यात पक्षानिलास्फालनोद्वेलपाथोदिवीची च पेटाहतागाध पाताळभाङ्कार संक्रुद्ध नागेन्द्र पीडा सृणीभाव भास्वन्नकश्रेण ये चण्डतुण्डाय नृत्यद्भुजङ्गभ्रुवे वज्रणेदंष्ट्रया तुभ्यमध्यात्मविद्या विधेया विधेया भवद्दास्यमापादयेथा दयेताश्च मे। मनुरनुगत पक्षिवक्त्रस्फुरत्तारकस्तावकश्चित्रभानुप्रिया शेखरस्त्रायतां नस्त्रिवर्गापवर्गप्रसूतिः परव्योमधामन्वलद्वेषु दर्पज्वलद्वाल्यखिल्य प्रतिज्ञावतीर्णस्थिरां तत्त्वबुद्धिं परां भक्तिधेनुम् जगन्मूलकन्दे मुकुन्दे महानन्ददोग्ध्रीं दधिता मुदाका महीनाम् अहीनाम् अहीनान्तक। षट्त्रिंशद्गणचरणो नरपरिपाटी नवीनगुम्भगणः विष्णुरथ दण्डकोऽयं विघटयतु विपक्षवाहिनी व्यूहम्। षट्त्रिंशद्गणचरणो नरपरिपाटी नवीनगुम्भगणः विष्णुरथ दण्डकोऽयं विघटयतु विपक्षवाहिनी व्यूहम्। विचित्रसिद्धिदस्सोऽयं वेङ्कटेश विपश्चिता गरुडध्वजतोषाय गीतो गरुडदण्डकः। विचित्रसिद्धिदस्सोऽयं वेङ्कटेश विपश्चिता गरुडध्वजतोषाय गीतो गरुडदण्डकः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीगरुडदण्डकः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। नमः पन्नगनद्धाय वैकुण्ठवशवर्तिने श्रुतिसिन्धुसुधोत्पाद मन्दराय गरुत्मते। नमः पन्नगनद्धाय वैकुण्ठवशवर्तिने श्रुतिसिन्धुसुधोत्पाद मन्दराय गरुत्मते। गरुडमखिलवेदनीडाधिरूढं द्विषत्पीडनोत्कण्ठिताकुण्ठवैकुण्ठपीठीकृतस्कन्धमीडे स्वनीडागतिप्रीतरुद्रासुकीर्तिस्थनाभोगगाढोपगूढस्फुरत्कण्टकव्रातवेधव्यथा वेपमान द्विजिह्वाधिपाकल्पविस्फार्यमाणस्फटावाटिका रत्नरोचिश्छटा राजिनीराजितं कान्तिकल्लोलिनीराजितम्। जय गरुड सुपर्णदर्वीकराहार देवाधिपाहारहारिन्दिवौकस्पतिक्षिप्तदम्भोळिदाराकिणाकल्प कल्पान्तवातूलकल्पोदयानल्पवीरायितोद्यच्चमत्कार दैत्यारि जैत्रध्वजारोह निर्धारितोत्कर्ष सङ्कर्षणात्मन् गरुत्मन्मरुत्पञ्चकाधीश सत्यादिमूर्ते न कश्चित् समस्ते नमस्ते पुनस्ते नमः। नाम इदमजहत्सपर्याय पर्याय निर्यात पक्षानिलास्फालनोद्वेलपाथोदिवीची च पेटाहतागाध पाताळभाङ्कार संक्रुद्ध नागेन्द्र पीडा सृणीभाव भास्वन्नकश्रेण ये चण्डतुण्डाय नृत्यद्भुजङ्गभ्रुवे वज्रणेदंष्ट्रया तुभ्यमध्यात्मविद्या विधेया विधेया भवद्दास्यमापादयेथा दयेताश्च मे। मनुरनुगतपक्षिवक्त्रस्फुरत्तारकस्तावकश्चित्रभानुप्रिया शेखरस्त्रायतां नस्त्रिवर्गापवर्गप्रसूतिः। परव्योमधामन्वलद्वेषु दर्पज्वलद्वाल्यखिल्य प्रतिज्ञावतीर्णस्थिरां तत्त्वबुद्धिं परां भक्तिधेनुम्। जगन्मूलकन्दे मुकुन्दे महानन्ददोग्ध्रीं दधिता मुदाका महीनाम् अहीनाम् अहीनान्तक। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः विष्णुरथ दण्डकोऽयं विघटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः विष्णुरथ दण्डकोऽयं विघटयतु विपक्षवाहिनी व्यूहम्। विचित्रसिद्धिदः सोऽयं वेङ्कटेश विपश्चिता गरुडध्वजतोषाय गीतो गरुडदण्डकः। विचित्रसिद्धिदः सोऽयं वेङ्कटेश विपश्चिता गरुडध्वजतोषाय गीतो गरुडदण्डकः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीगरुडदण्डकः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। नमः पन्नगनद्धाय वैकुण्ठवशवर्तिने श्रुतिसिन्धुसुधोत्पाद मन्दराय गरुत्मते। नमः पन्नगनद्धाय वैकुण्ठवशवर्तिने श्रुतिसिन्धुसुधोत्पाद मन्दराय गरुत्मते। गरुडमखिलवेदनीडाधिरूढं द्विषत्पीडनोत्कण्ठिताकुण्ठवैकुण्ठपीठीकृतस्कन्धमीडे स्वनीडागतिप्रीतरुद्रासुकीर्तिस्थना भोगगाढोपगूढस्फुरत्कण्टकव्रातवेधव्यथा वेपमान द्विजिह्वाधिपाकल्पविश्वार्यमाणस्फटावाटिका रत्नरोचिश्छटा राजिनीराजितं कान्तिकल्लोलिनीराजितम्। जय गरुडसुपर्णदर्वीकराहारदेवाधिपाहारहारिन्दिवौकस्पतिक्षिप्तदम्भोळिदाराकिणाकल्प कल्पान्तवातूलकल्पोदयानल्पवीरायितोद्यच्चमत्कार दैत्यारि जैत्रध्वजारोह निर्धारितोत्कर्ष सङ्कर्षणात्मन् गरुत्मन्मरुत्पञ्चकाधीश सत्यादिमूर्ते न कश्चित् समस्ते नमस्ते पुनस्ते नमः। नाम इदमजहत्सपर्याय पर्याय निर्यात पक्षानिलास्फालनोद्वेलपाथोदिवीची च पेटाहतागाध पाताळभाङ्कार संक्रुद्ध नागेन्द्र पीडा सृणी भाव भास्वन्नकश्रेण ये चण्डतुण्डाय नृत्यद्भुजङ्गभ्रुवे वज्रणेदंष्ट्रया तुभ्यमध्यात्मविद्या विधेया विधेया भवद्दास्यमापादयेथा दयेताश्च मे। मनुरनुगतपक्षिवक्त्रस्फुरत्तारकस्तावकश्चित्रभानुप्रिया शेखरस्त्रायतां नस्त्रिवर्गापवर्गप्रसूतिः परव्योमधामन्वलद्वेषु दर्पज्वलद्वाल्यखिल्य प्रतिज्ञावतीर्णस्थिरां तत्त्वबुद्धिं परां भक्तिधेनुम्। जगन्मूलकन्दे मुकुन्दे महानन्ददोग्ध्रीं दधिता मुदाका महीनाम् अहीनाम् अहीनान्तक। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः विष्णुरथ दण्डकोऽयं विघटयतु विपक्षवाहिनी व्यूहम्। 36 गणचरणो नरपरिपाटी नवीनगुम्भगणः। विष्णुरथ दण्डकोऽयं विघटयतु विपक्षवाहिनी व्यूहम्। विचित्रसिद्धिदः सोऽयं वेङ्कटेश विपश्चिता गरुडध्वजतोषाय गीतो गरुडदण्डकः। विचित्रसिद्धिदः सोऽयं वेङ्कटेश विपश्चिता गरुडध्वजतोषाय गीतो गरुडदण्डकः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीगरुडदण्डकः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। नमः पन्नगनद्धाय वैकुण्ठवशवर्तिने श्रुतिसिन्धुसुधोत्पाद मन्दराय गरुत्मते। नमः पन्नगनद्धाय वैकुण्ठवशवर्तिने श्रुतिसिन्धुसुधोत्पाद मन्दराय गरुत्मते। गरुडमखिलवेदनीडाधिरूढं द्विषत्पीडनोत्कण्ठिताकुण्ठवैकुण्ठपीठीकृतस्कन्धमीडे स्वनीडागतिप्रीतरुद्रासुकीर्तिस्थनाभोगगाढोपगूढस्फुरत्कण्टकव्रातवेधव्यथा वेपमान द्विजिह्वाधिपाकल्पविश्वार्यमाणस्फटावाटिका रत्नरोचिश्छटा राजिनीराजितं कान्तिकल्लोलिनीराजितम्। जय गरुडसुपर्णदर्वीकराहारदेवाधिपाहारहारिन्दिवौकस्पतिक्षिप्तदम्भोळिदाराकिणाकल्प कल्पान्तवातूलकल्पोदयानल्पवीरायितोद्यच्चमत्कार दैत्यारि जैत्रध्वजारोह निर्धारितोत्कर्ष सङ्कर्षणात्मन् गरुत्मन्मरुत्पञ्चकाधीश सत्यादिमूर्ते न कश्चित् समस्ते नमस्ते पुनस्ते नमः। नाम इदमजहत्सपर्याय पर्याय निर्यात पक्षानिलास्फालनोद्वेलपाथोदिवीची च पेटाहतागाध पाताळभाङ्कार संक्रुद्ध नागेन्द्र पीडा सृणीभावभास्वन्नकश्रेण ये चण्डतुण्डाय नृत्यद्भुजङ्गभ्रुवे वज्रणे दंष्ट्रया तुभ्यमध्यात्मविद्या विधेया विधेया भवद्दास्यमापादयेथा दयेताश्च मे। मनुरनुगत पक्षिवक्त्रस्फुरत्तारकस्तावकश्चित्रभानुप्रिया शेखरस्त्रायतां नस्त्रिवर्गापवर्गप्रसूतिः परव्योमधामन्वलद्वेषु दर्पज्वलद्वाल्यखिल्य प्रतिज्ञावतीर्णस्थिरां तत्त्वबुद्धिं परां भक्तिधेनुम् जगन्मूलकन्दे मुकुन्दे महानन्ददोग्ध्रीं दधिता मुदा कामहीनाम् अहीनाम् अहीनान्तक। षट्त्रिंशद्गणचरणो नरपरिपाटी नवीनगुम्भगणः विष्णुरथ दण्डकोऽयं विघटयतु विपक्षवाहिनी व्यूहम्। षट्त्रिंशद्गणचरणो नरपरिपाटी नवीनगुम्भगणः विष्णुरथ दण्डकोऽयं विघटयतु विपक्षवाहिनी व्यूहम्। विचित्रसिद्धिदः सोऽयं वेङ्कटेश विपश्चिता गरुडध्वजतोषाय गीतो गरुडदण्डकः। विचित्रसिद्धिदः सोऽयं वेङ्कटेश विपश्चिता गरुडध्वजतोषाय गीतो गरुडदण्डकः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय। वेदान्तगुरवे नमः।